श्री गणेशाय नमः। अथ श्री हनुमत्कवचं विनियोगः। अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः। श्रीराम ऋषिः श्री हनुमान देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजां श्री हनुमानिति मन्त्रः मर्कटराडिति कीलकां वज्रकायीति कवचं बलवानिति योनिः दृष्टायुधेति अस्त्रां सर्वकारसिद्ध्यर्थे जपे विनियोगः। ध्यानं ध्यायेद्बालदिवाकरद्युतिनिभां देवारिदर्पापहं देवेन्द्रप्रमुखं समस्तयशसां देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतां सुव्यक्ततत्त्वप्रियां षण्डक्तारुणलोचनं पवनजं पीताम्बरालङ्कृताम्। ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय हुं हुं फट् स्वाहा। प्राचां वज्रतनुः पातु आग्नेयामग्निना जितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तराद्दिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ईशान्यामीशं पातु पातु यत्नेन नान्यथा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णो पात्युपकर्णस्यास्तथा शिण्यक्षसंहरः हनुन्मान्मे हनु पातु नासिकाङ्घ्रिमनासिजीत् चतुर्वक्त्रहरु वक्त्रां पातु दन्तानि सर्वदा शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वरणाङ्गुलीयधारिकः नखान्नखायुधः पातु कङ्कणी भञ्जत्स्तनौ वक्षः पात्वश्वं वक्षघ्नौ महोदरहरुदरां केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठां पातु रणे पृष्ठां नादेयः सर्वदा हितः गुदं रक्तगुदं पातु गुह्यं गुह्यसत्लिङ्गकः ऊरु पात्वहितशूरु भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्ता पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयः ध्वंसी रोमकूपानि पातु मे अहनि पात्वहिताबध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतोज्जया
जलिग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमद्कवचं यस्तु पठेत् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वरा ध्यायेद्बालदिवाकरद्युतिनिभां देवारिदर्पापहां देवीन्द्रप्रमुखं समस्तयशसां देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतां सुव्यक्ततत्त्वप्रियां सण्डक्तारुणलोचनं पवनजं पीताम्बरालङ्कृताम् ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय हुं हुं फट् स्वाहा प्राचां वज्रतनुः पातु आग्नेयामग्निना जितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तराद्दिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ईशान्यामीशं पातु पातु यत्नेन नान्यथा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपातिपकर्णस्यास्तथा शिण्यक्षसंहरः हनून्मान्मे हनू पातु नासिकाङ्घ्रिमनासिजीत् चतुर्वक्त्रहरुवक्त्रां पातु दन्तानि सर्वदा शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वरणाङ्गुलीयधारिकः नखान्नखायुधः पातु कङ्कणी भञ्जत्स्तनौ वक्षः पात्वश्वं वक्षघ्नो महोदरहरुदरां केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदं पातु गुह्यं गुह्यसत्लिङ्गकः ऊरु पात्वहितशूरु भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्ता पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयः ध्वंसी रोमकूपानि पातु मे अहनि पात्वहिताबध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतोज्जया जलिग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः
गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमद्कवचं यस्तु पठेत् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वरा ध्यायेद्बालदिवाकरद्युतिनिभां देवारिदर्पापहां देवीन्द्रप्रमुखां समस्तयशसां देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतां सुव्यक्ततत्त्वप्रियां सण्डक्तारुणलोचनं पवनजं पीताम्बरालङ्कृताम् ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय हुं हुं फट् स्वाहा प्राचां वज्रतनुः पातु आग्नेयामग्निना जितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तराद्दिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ईशान्यामीशं पातु पातु यत्नेन नान्यथा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णो पात्युपकर्णस्यास्तथा शिण्यक्षसंहरः हनून्मान्मे हनू पातु नासिकाङ्घ्रिमनासिजीत् चतुर्वक्त्रहरुवक्त्रां पातु दन्तानि सर्वदा शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारिकः नखान्नखायुधः पातु कङ्कणी भञ्जत्स्तनौ वक्षः पात्वश्वं वक्षघ्नौ महोदरहरुदरां केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदं पातु गुह्यं गुह्यसत्लिङ्गकः ऊरु पात्वहितशूरु भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्ता पादः पात्वनिशम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयः ध्वंसी रोमकूपानि पातु मे अहनि पात्वहिताबध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतोज्जया जलेग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमद्कवचं यस्तु पठेत् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वरा
ध्यायेद्बालदिवाकरद्युतिनिभां देवारिदर्पापहां देवीन्द्रप्रमुखां समस्तयशसां देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतां सुव्यक्ततत्त्वप्रियां सण्डक्तारुणलोचनं पवनजं पीताम्बरालङ्कृताम्। ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय हुं हुं फट् स्वाहा। प्राचां वज्रतनुः पातु आग्नेयामग्निना जितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तराद्दिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ईशान्यामीशं पातु पातु यत्नेन नान्यथा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णो पातिपकर्णस्यास्तथा शिण्यक्षसंहरः हनून्मान्मे हनू पातु नासिकाङ्घ्रिमनासिजीत् चतुर्वक्त्रहरु वक्त्रां पातु दन्तानि सर्वदा शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलीयधारिकः नखान्नखायुधः पातु कङ्कणी भञ्जत्स्तनौ वक्षः पात्वश्वमवक्षघ्नो महोदरहरुदरां केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदं पातु गुह्यं गुह्यसत्लिङ्गकः ऊरु पात्वहितः सूरु भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्ता पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयः ध्वंसी रोमकूपानि पातु मे अहनि पात्वहिताबध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतोज्जया जलेग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमद्कवचं यस्तु पठेत् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वरा ध्यायेद्बालदिवाकरद्युतिनिभां देवारिदर्पापहां देवीन्द्रप्रमुखां समस्तयशसां देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतां
सुव्यक्ततत्त्वप्रियां षण्डक्तारुणलोचनं पवनजं पीताम्बरालङ्कृताम्। ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय हुं हुं फट् स्वाहा। प्राचां वज्रतनुः पातु आग्नेयामग्निना जितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तराद्दिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ईशान्यामीशं पातु पातु यत्नेन नान्यथा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपातिपकर्णस्यास्तथा शिण्यक्षसंहरः हनून्मान्मे हनू पातु नासिकाङ्घ्रिमनासिजीत् चतुर्वक्त्रहरुवक्त्रां पातु दन्तानि सर्वदा शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धो मे सन्धिकारकः अङ्गुलिः पातु रामस्य वरणाङ्गुलीयधारिकः नखान्नखायुधः पातु कङ्कणी भञ्जत्स्तनौ वक्षः पात्वश्वं वक्षघ्नो महोदरहरुदराम् केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदं पातु गुह्यं गुह्यसत्लिङ्गकः ऊरु पात्वहितस्सूरु भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्ता पादः पात्वनिशम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयः ध्वंसी रोमकूपानि पातु मे अहनि पात्वहिताबध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतोज्जया जलेग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेत् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वरा ध्यायेद्बालदिवाकरद्युतिनिभां देवारिदर्पापहां देवीन्द्रप्रमुखां समस्तयशसां देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतां सुव्यक्ततत्त्वप्रियां षण्डक्तारुणलोचनं पवनजं पीताम्बरालङ्कृताम्। ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि
मम साधै हुं हुं फट् स्वाहा। प्राचां वज्रतनुः पातु आग्नेयामग्निना जितः। यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः। नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः। वायव्यां वायुजः पातु प्रयत्नेनोत्तराद्दिशः। पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान्। ईशान्यामीशशं पातु पातु यत्नेन नान्यथा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः। कर्णोपातिपकर्णस्यास्तथा शिण्यक्षसंहरः। हनून्मान्मे हनू पातु नासिकाङ्घ्रिमनासिजीत्। चतुर्वक्त्रहरु वक्त्रां पातु दन्तानि सर्वदा। शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः। भुजो भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारिकः। नखान्नखायुधः पातु कङ्कणी भञ्जत्स्तनौ। वक्षः पात्वश्वं वक्षघ्नो महोदरहरुदराम्। केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान्। पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदं पातु गुह्यं गुह्यसत्लिङ्गकः। ऊरु पात्वहितशूरु भञ्जनो ग्रामसत्वरः। स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः। दैत्यानां शीर्षविन्यस्ता पादः पात्वनिशम्पदौ। यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाह्वयः ध्वंसी रोमकूपानि पातु मे। अहनि पात्वहिताबध्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्ध्यानकारण्यां रामायानीय दत्तवान्। सङ्ग्रामे तु महामोहान् सर्वदा सर्वतोज्जया। जलेग्रहहरः पातु वने लङ्कावनान्तकृत्। स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः। सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः। गृहे मां पातु सर्वत्र कदलीवनमन्दिरः। हनुमद्कवचं यस्तु पठेत् विद्वान् विचक्षणः। तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वरा। ध्यायेद्बालदिवाकरद्युतिनिभां देवारिदर्पापहां। देवीन्द्रप्रमुखं समस्तयशसां देदीप्यमानं रुचा। सुग्रीवादिसमस्तवानरयुतां सुव्यक्ततत्त्वप्रियां। सण्डक्तारुणलोचनं पवनजं पीताम्बरालङ्कृताम्। ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधै हुं हुं फट् स्वाहा। प्राचां वज्रतनुः पातु आग्नेयामग्निना जितः। यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः।
नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तराद्दिशः पातु लक्ष्मणशोकाग्नौ गमनः सर्वदा महान् ईशान्यामीशशं पातु पातु यत्नेन नान्यथा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णो पातिपकर्णस्यास्तथा शिण्यक्षसंहरः हनून्मान्मे हनू पातु नासिकाङ्घ्रिमनासिजीत् चतुर्वक्त्रहरुवक्त्रां पातु दन्तानि सर्वदा शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलीयधारिकः नखान्नखायुधः पातु कङ्कणी भञ्जत्स्तनौ वक्षः पात्वश्वं वक्षघ्नौ महोदरहरुदराम् केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठां पातु रणे पृष्ठां नादेयः सर्वदा हितः गुदं रक्तगुदं पातु गुह्यं गुह्यसत्लिङ्गकः ऊरु पात्वहितः सूरु भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्ता पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयः ध्वंसी रोमकूपानि पातु मे अहनि पात्वहिताबध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतोज्जया जलिग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमद्कवचं यस्तु पठेत् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वरा ध्यायेद्बालदिवाकरद्युतिनिभां देवारिदर्पापहां देवीन्द्रप्रमुखं समस्तयशसां देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतां सुव्यक्ततत्त्वप्रियां षण्डक्तारुणलोचनं पवनजं पीताम्बरालङ्कृताम् ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय हुं हुं फट् स्वाहा प्राचां वज्रतनुः पातु आग्नेयामग्निनाजितः याम्यां पात्वञ्जनीपुत्रो शोकाग्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तराद्दिशः पातु लक्ष्मणशोकाग्नौ गमनः सर्वदा महान्
एषान्यामीशशं पातु पातु यत्नेन नान्यथा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपातिपकर्णस्यास्तथा शिण्यक्षसंहरः हनुन्मान्मे हनु पातु नासिकाङ्घ्रिमनासिजीत् चतुर्वक्त्रहरुवक्त्रां पातु दन्तानि सर्वदा शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धो मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलीयधारिकः नखान्नखायुधः पातु कङ्कणी भञ्जत्स्तनौ वक्षः पात्वश्वं वक्षघ्नो महोदरहरुदराम् केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदं पातु गुह्यं गुह्यसत्लिङ्गकः ऊरु पात्वहितस्सूरु भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्ता पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयः ध्वंसी रोमकूपानि पातु मे अहनि पात्वहिताबध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतोज्जया जलेग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमद्कवचं यस्तु पठेत् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वरा ध्यायेद्बालदिवाकरद्युतिनिभां देवारिदर्पापहां देवीन्द्रप्रमुखं समस्तयशसां देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतां सुव्यक्ततत्त्वप्रियां सण्डक्तारुणलोचनं पवनजं पीताम्बरालङ्कृताम् ॐ श्रीहनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय हुं हुं फट् स्वाहा प्राचां वज्रतनुः पातु आग्नेयामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तराद्दिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ईशान्यामीशशं पातु पातु यत्नेन नान्यथा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपातिपकर्णस्यास्तथा शिण्यक्षसंहरः
हनुन्मान् मे हनु पातु नासिकाङ्घ्रिमनासिजीत् चतुर्वक्त्रहरु वक्त्रां पातु दन्तानि सर्वदा शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारिकः नखान्नखायुधः पातु कङ्कणी भञ्जत्स्तनौ वक्षः पात्वश्वं वक्षघ्नौ महोदरहरुदराम् केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदं पातु गुह्यं गुह्यसत्लिङ्गकः ऊरु पात्वहितशूरु भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्ता पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयः ध्वंसी रोमकूपानि पातु मे अहनि पात्वहिताबध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जया जलेग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमद्कवचं यस्तु पठेत् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वरा।